خش تمام، اهم كلمه طبعا يرجع لك شيء من بس بقى هون هون تفابي اذا بشم جالك شيء ترم تقدم في كومبي يبم اترك طبعا تدن ترم يبم برتدي اكستنشن جيت هاب ريبوزيتوري وانس تو ساين ان يوزنج جيت هاب اهم الو دي نودام يبم كرته اذا بشم كومبي برتدي تدن ترم هم بريدكشن اترك كومبي تشدي اتر بشد اتر اگدم तत्र हेच आई हेड इति आगतम हे ई एन हेड इति आगतम अस्माभिः सम्पाद्यमाना सञ्चिका अत्र वर्तते रघुवीर गो एड इति अस्तु वा अत्र गत्वा अहम् एवम् उद्घाटयितुं शक्नोमि यत् किञ्चित् मम सङ्गणके कृतम् अत्र एतत् सङ्गणके कृतं मया एतत् मम सङ्गणकमस्ति तस्मिन् एतत् अस्मिन् गवाक्षे मया किञ्चित् उट्टङ्कितं तद् अन्तर्जाले इदानीं रक्षितमस्ति अन्तर्जाले यस्य कस्यचनापि सङ्गणके गत्वा अहम् एतत् इमां सञ्चिकाम् उद्घाट्य किमपि उट्टङ्कयितुं शक्नोमि उदाहरणार्थं किं मया पूर्वं पेस्ट् कृतम् अस्तु एतत् मैक्रोमीटर् मिलिमीटर् एवम् अहम् इदानीं पेस्ट् कृतवान् अग्रिमम् अपि अहम् एकां पङ्क्तिं स्थापयित्वा कथं रक्षणीयम् इति दर्शयिष्यति दशिमानम् इति प्रायेण न स्थापितम् अस्तु पश्यतु इमं पुनः इमम् एवं पङ्क्तिं स्थापयामि तदनन्तरं दशिमान इति स्थापयामि तदनन्तरं लेन्त् आयस इत्यपि स्थापयामि एवं एतावत् इतोपि एकः शब्दः अस्माकं कोशे योजितः एवं योजितं शब्दम् अहं किं करोमि रक्षितुमिच्छामि रक्षणार्थम् अहं किं करोमि अत्र एक्स्प्लोरर् इति अत्र गच्छामि सोर्स् कण्ट्रोल् इति सोर्स् कण्ट्रोल् इत्यत्र गत्वा अत्र केवलं किमपि दशिमानम् अथवा किमपि इतोपि एकः एडेड् वर्ड् शब्दो योजितः इति किमपि उट्टङ्क्य कमिट् अण्ड् पुश् इति करोमि तावदेव तर्हि मम कार्यं रक्षितम् इति इदानीम् अहम् अन्तर्जाले गत्वा सत्येन रक्षितं वा इति वृरीकर्तुं शक्नोमि तत् कथमिति दर्शयामि पश्यतु अत्र पश्यतु इदानीम् अहम् एतत् त्रयम् उट्टङ्कितवान् अन्तर्जाले गत्वा रक्षितमस्ति कापि समस्या नास्ति एतत् विश्वे कोटिशः जन लक्षशः जनैः प्रयुज्यमानं किमपि सर्वर् अस्ति अतः सर्वं सम्यक् चलति कथं प्रयुक्तव्यम् इत्येव ज्ञातव्यं यदा यथा अहं दर्शितवान् प्रयोजनं अत्यन्तं सरलम् एवं गच्छति चेत् समीचीनसञ्चिकां लब्धुं शक्नोति उद्घाटयितुं शक्नोति यः कोऽपि यतः कुतश्चिदपि उट्टङ्कयितुं शक्नोति तदनन्तरम् अत्र गत्वा सेव् कर्तुं शक्नोति तदनन्तरं तद् अन्तर्जाले सार्वजनिकरीत्या प्रकाशितं भवति तद् प्रकाशनसमनन्तरमेव किमपि यन्त्रं चलति अत्र यद् दर्श्यते तद् झटिति तत्क्षणं कोशः उत्पाद्यते इदानीम् अस्माकं कोशे पश्यतु एकं द्वे त्रीणि चत्वारि चत्वारः शब्दाः सन्ति चत्वारः अर्थाः सन्ति क्षम्यतां चत्वारः अर्थाः शब्दास्तु अनेके सन्ति चत्वारः अर्थाः जन्यमानेन कोशेन सिद्धं जन्यमाने कोशे सिद्धं भवति तद् यः कोऽपि तस्य सङ्गणके सङ्गणकयन्त्रे वा दूरवाण्यां वा तद् नूतनतमकोशम् आकृष्य स्थापयति चेत् अस्मिन् क्षणे एव अन्वेष्टुं शक्नोति मैक्रोमीटर् इत्युक्ते रघुवीरकोशे किम् अस्ति इति एवं तन्त्रमस्ति तत्र भवद्भिः किं करणीयम् एतादृश विन्यासस्तु एवं करणीयम् इति भवद्भिः ज्ञातं तत्र आदौ विन्यासस्य विषये प्रष्टुमिच्छामि सः विषयः स्पष्टो वा आमां स्पष्टं महोदय भवद्भिः अङ्गीकृतं उत्तमं महोदय समीचीनम् अस्तु अपि च विन्यासविषये इतोपि अग्रे काश्चन समस्याः भवन्ति तद् यथा अनेके अर्थाः भवन्ति उदाहरणार्थं पश्यतु भवद्भिः यथा पूर्वं दर्शितं
तद् विन्यासविषये पश्चात् इतोपि चर्चनीयं भवति, तद् सद्यः न वदामि. तदनन्तरं कथं करणीयम् इत्यस्मिन् विषये आदौ भवद्भिः github.com इत्यत्र गत्वा सैन् अप् करणीयम्. किं महोदय? वदामि वदामि. अत्र github.com इत्यत्र गन्तव्यं, तत्र गत्वा पूर्वमेव लेखा नास्ति चेत् लेखा स्रष्टव्या, तत् प्रथमं कार्यम्. एवं किमपि किमपि पृच्छति भवद्भिः पूरयित्वा, एषा मम लेखा इति निश्चेतव्यं. तद् निश्चित्य अहं मह्यं प्रेषयतु, अहं भवद्भ्यां वा भवद्भ्यः वा एतादृशं सङ्केतं प्रेषयामि, एतादृशं सङ्केतं प्रेषयामि. आमां तत् उद्घाटयन्ति चेत् एतादृशं लभिष्यन्ते, लब्ध्वा सुखेन कार्यं कर्तुं शक्नोमि. स्पष्टं वा? आमां स्पष्टं महोदय. अस्तु महोदय, इदानीम् अस्माकम् एकवारं सर्वं सर्वर् दर्शयितुम् इच्छामि महोदय. एकवारं दर्शयितुम् इच्छति वा? दर्शयतु दर्शयतु दर्शयतु. अहं मम स्क्रीन् शेर् स्टाप्. महोदय, अत्र वदतु. अस्माकं सर्वर् मध्ये एवम् अस्ति, इदानीं PDF पुस्तकम् अस्ति, एवं दक्षिणवर्षे अस्ति PDF पुस्तकं, तत्र OCR पुस्तकम् अस्ति मम वर्षे, एवं तत्र OCR मध्ये एवम् अस्ति OCR. अस्माकम् एतत् PDF भग्नं कृत्वा OCR कृतम्, OCR मध्ये मम पार्श्वे एवं एवमस्ति. अस्तु OCR एवं रूपेण आगतम् अस्ति. इदानीम् एतत् कथं तर्हि OCR मध्ये एवं कुर्मः महोदय? अत्रैव यत्किमपि अस्माकं भवति अत्र एवं रूपेण नाम सिद्धता एवं रूपेण यदि वयम् एवं रूपेण वा कथम् एवं सम्यक् रूपेण सिद्धतां कुर्मः, तदनन्तरं सब्मिट् बुक् अत्र आगच्छति महोदय. सब्मिट् बुक् इति सम्पूर्णं भवति चेत् सब्मिट् बुक् क्रियते, तदनन्तरं तत् प्रकाशनं भवति नाम सर्वर् मध्ये. तदपि दर्शयामि प्रकाशनं नाम कथम्. अत्र एकं पुस्तकं अस्माकं प्रकाशनपुस्तकं ईभारती करोतु. एतादृशं यथा अस्माकं पुस्तकम् अस्ति, एवं तत्र पुस्तकानि एवं सन्ति, एवं रूपेण पुस्तकानि सन्ति, परन्तु अस्माकं यदा प्रकाशनं भवति एवं पुस्तकम् अस्ति चेत् एतस्य प्रकाशनं दर्शयामि. एतस्य प्रकाशनं रीड् यूनिकोड् मध्ये, एतत्तु एतत् वार्क् मध्ये अस्ति. भवत्या भवत्याः पुस्तकं तदेव दर्शयामि, अत्र आगच्छामि, चिन्ता नास्ति. यथा एक अत्र आङ्ग्लभारतीयपक्षी नामावली इति एकं पुस्तकम् आसीत्, अस्तु तत् कृतं, तत्तु अत्र एवं रूपेण अस्ति. PDF दर्शयामि एकवारं महोदय. एवं रूपेण अत्र आसीत्, एवं रूपेण आसीत् अत्र पुस्तके. तत्तु वयं प्रकाशनं डिजिटलैसेशन् कृत्वा प्रकाशनं कृतवन्तः एवं रूपेण, एवं रूपेण प्रकाशनं कृतवन्तः. अस्माकं एवं रूपेण प्रकाशनं भवति अत्र, अतः एतादृशं वयं कृतवन्तः. अस्माकं बुद्ध्या यदस्ति तदस्माकं सार्भार् अनुगुणं, सार्भार् मध्ये अधिकं किमपि कर्तुं तथा न शक्नुमः, अतः
अस्माकं सामर्थ्यानुगुणम् एवं च सर्वर् सर्वर् दृष्ट्वा वयम् एवं रूपेण कृतवन्तः. अस्मिन् सन्दर्भे तर्हि वयं रघुवीरस्य कोशं यदि प्रकाशनं कर्तुम् इच्छामः एकवारं पश्यामि. तर्हि अत्र नाम यूनिकोड् मध्ये अत्र कथं सज्जीकरणं कुर्मः, तत्रैव अस्माकं संशयः. अस्तु, आदौ भवद्भिः यत् कृतं तत् शोभनम् एकस्तरे एकस्मिन् स्तरे तद् प्रशंस्यं ग्राह्यं च, परं तु न बहु प्रयोजनाय, यतोहि कश्चन कश्चन पक्षिणं पश्यति अथवा पक्षिणं स्मरति, तस्मिन् विषये भाषितुम् इच्छति. कार्वस् इण्डिका इति किमपि पक्षिणः नाम भवति, तद् भारतीयभाषासु वक्तुम् इच्छति. तदर्थं सः कुत्रचित् दूरवाण्यां भवत् जालक्षेत्रम् ई भारतीसम्पत् .in इत्यत्र गत्वा इमं कोशम् अन्विष्य उद्घाट्य तदनन्तरम् अन्वेष्टुं काठिन्यम् अनुभविष्यति. एवं स्क्राल् कृत्वा अन्वेष्टुं तस्य स्थाने यथा मया दर्शितं तद् सरलतया कथम् अन्वेष्टव्यं दूरवाणीयन्त्रे अथवा यस्मिन् कस्मिंश्चिदपि यन्त्रे यथा सरलतया अर्थः लभ्येत तादृशम् अस्माभिः प्रकाशनीयम्. अतः मम सूचना अस्ति यत् भवन्तः विशिष्य एतद् अस्य करिष्यमाणस्य कोशस्य रघुवीरकोशस्य उट्टङ्कनं भवतां सर्वर् मध्ये न कुर्वन्तु. तद् भवतां सर्वर् मध्ये स्थापयितुमिच्छन्ति चेत् सुखेन स्थापयितुं शक्नुवन्तु पश्चात्, तत्र चिन्ता मास्तु. यान्त्रिकरीत्या पाठं परिवर्त्य अत्र पेस्ट् कर्तुं शक्यते, तत्र चिन्ता नास्ति. परन्तु इतः तत्र नेतुं काठिन्यं भवति. अन्येषु यन्त्रेषु यथा साधारणशब्दकोशाः भवन्ति, जनाः प्रयुञ्जते, तेषाम् आनुकूल्यार्थं यथा भवति तादृशं न भवति. अतः एतादृशं यथा मया दर्शितं तादृशं प्लेन् टेक्स्ट् रीत्या अन्तर्जाले अन्यत्र रक्षन्तु. तदनन्तरं भवतां सर्वर् मध्ये यथा चारुरीत्या एवं यथा भवान् दर्शयति सर्च् कर्तुं शक्यते, यूनिकोड् मध्ये पठितुं शक्यते इति, तादृशं स्थापयितुं कापि समस्या नास्ति. तद् भवान् अवश्यं कर्तुं शक्नोति, अधिकश्रमः न भवति. परन्तु अत्र स्थापयित्वा तदनन्तरम् एतद् चालक्षेत्रे अस्मात् चालक्षेत्रात् सर्वं गृहीत्वा पश्चात् यथा मया दर्शितं टेक्स्ट् फैल् बेबिलान् फैल् तादृशं जनयामि इति क्रमः भवति चेत् तत्र महती समस्या भवति, यतोहि तत्र मानुषप्रयत्नो अधिको भवति. अतः मम सूचना अस्ति समीचीनं भवतां सर्वर् साधारणपुस्तकानां कृते प्रायेण पर्याप्तं स्यात् न वा स्यात् तत्र भिन्नः विचारः. परन्तु सद्यः भवान् अस्य कोशस्य कृते अस्य प्रयोगं न कुर्वन्तु, एकत्र पी डी एफ़् उद्घाट्य रक्षतु भवतः सङ्गणकयन्त्रे एकस्मिन् पार्श्वे, अपरस्मिन् पार्श्वे टेक्स्ट् फैल् अथवा एतद् जालक्षेत्रं यथा मया दर्शितं तदुद्घाट्य रक्षतु. तदनन्तरं दक्षिणपार्श्वे दृष्ट्वा मम पार्श्वे समीकरोतु तावदेव. अस्तु तर्हि तथा तर्हि तर्हि महोदय अत्र सर्वर् मध्ये यदि वयं पश्यामः चेत् यथा कृतं तथा चलति न वा महोदय? एवं रूपेण क्रियते चेत् धन्यवादनस्मि, न चलति न चलति. किमर्थं चेत् इदानीं पश्यतु एतत् मनुष्यः पठितुं शक्नुवन्ति सत्यं, परन्तु यन्त्रेण पठनीयम् इति अस्माकम् इच्छा. यन्त्रं किं भवति इदानीं पश्यतु, यन्त्रम् एतद् यद् अहं मनुष्यरूपेण पठन् अस्मि लीन डिसाल्ड् इति, तद् यन्त्रं पठित्वा जानीयात् मम प्रयोक्ता लीन इत्यन्विष्यति चेत् डिसाल्ड् इत्येव दर्शनीयम्, अन्यत् किमपि न दर्शनीयम् इति यन्त्रं जानीयात्. यन्त्रं तु एतद् न पठितुं शक्नोति. यन्त्राय यथा लघुबालकेभ्यः वक्तव्यं तादृशं वक्तव्यं भवति, तादृशवचनस्य शैली काचन भवति, यन्त्रस्य भाषा भवति. अतः यथा यन्त्राय अवगम्यते तथा अस्माभिः अत्रत्यसूचनाः विन्यसनीयाः इति मुख्यः विचारः. एतत्तु मनुष्याणां कृते सरलं, कागदपुस्तकसदृशं दृश्यते समीचीनं, परन्तु यन्त्रस्य कृते न पर्याप्तम्. अतः एतत् न पर्याप्तम् इति वचनं सत्यं महोदय. वस्तुतः अस्माकं तु अत्र अस्ति सर्वर् मध्ये एव दर्शनीयं महोदय, सर्वर् मध्ये एव पुस्तकं प्रकाशनं करणीयं, यतोहि तत्र तु IKS प्रोजेक्ट् तः एव अस्ति एतत्. जानामि इदानीम् MVR शास्त्री महोदयः मह्यं किम् उक्तवान् इति चेत्, अहम् एतत् अनेन स्टार्डिक्ट् कोशानपि उत्पादयितुम् इच्छामि इति. सर्वर् मध्ये दर्शयन्तु, IKS प्रोजेक्ट् अस्ति, सर्वर् मध्ये दर्शयिष्यामः इति अस्माकं प्रतीक्षा अस्ति इति भवान् वदति, सन्तोषः दर्शयन्तु.
तत्र कापि समस्या नास्ति. यद् इदानीं मया टेक्स्ट् फैल् मध्ये दर्शितं तद् कन्वर्ट् कृत्वा अथवा स्थापयितुं शक्यते यान्त्रिकरीत्या, तत्र अधिकः प्रयत्नः नास्ति. अतः अत्र दर्शयितुं न काचन बाधा अस्ति. आदौ यन्त्रं यथा अवगच्छेत् तथा सर्वं पाठं विन्यस्यतु, तदनन्तरं अत्र स्थापयितुं न कश्चन क्लेशः. अस्तु तर्हि महोदय, अस्तु वा? अहं आम् महोदय, एतावत् यत्किञ्चित् भाषितं तस्य रेकार्डिङ्ग् स्वीकृतवान्, तद् आमां यूट्यूब् मध्ये आमां स्थापयितुं महोदय, कृपया तद् प्रेषयन्तु। एतत्तु न प्रेषयामि, पूर्वतनं प्रेषयामि. नास्ति इति, भवान् यत् पूर्वं नाम पूर्वं पूर्वभागे रेकार्डिङ्ग् करणात् पूर्वमेव यत् उक्तवान् तत्तु नास्ति अत्र रेकार्डिङ्ग् मध्ये, प्रायः नास्ति. चिन्तयामि। अस्तु, आम् सत्यं, तद् पुनः दर्शनीयं वा? तद् एकवारं दर्शयतु महोदय, रेकार्डिङ्ग् तदपि भवति, अस्तु अस्तु, भवतु सौकर्यं भवति। क्षणं, स्क्रीन् शेर् तर्हि भवतः पिदधामि. आमाम् अस्माकं अत्रैव अत्रैव महोदय क्रियते चेत् भवति किल महोदय? न न मम न सङ्गणके एनिडेक्स् नास्ति, सत्यम् एनिडेक्स् नास्ति महोदय, सत्यम्। ओके अस्तु महोदय। इदानीं न जानामि, तत्र ज़ूम् मध्ये 40 निमेषाणि एव भवन्ति. इदानीं सद्यः निर्गच्छेत्, पश्यामः. शक्यते दर्शयामि. अस्तु, कोशस्य आकृतिः एवं भवति. तत्र प्रत्येकस्य अर्थस्य पङ्क्तित्रयं भवति. एतत् प्रथमायाम् महोदय सर्व, एतत् महोदय वेब्सैट् किम् अस्ति आन्लैन् मध्ये? रघुवीर जीओवी डॉट डीडी, एतत् डब्ल्यून् वा? सञ्चिकायाः नाम, सञ्चिकायाः नाम, प्रत्येकस्याः सञ्चिकायाः नाम भवति खलु. उदाहरणार्थं एतत् सञ्चिका कथम् उद्घाटनं भवति महोदय? एतत् सञ्चिका कथम् उद्घाटनं भवति? तत्पूर्वं दर्शितं खलु, तद् रेकार्डिङ्ग् मध्ये अस्ति. पश्चात् पश्यतु भवान्, तद् अस्तु तत्तु अस्तु, रेकार्डिङ्ग् मध्ये अस्ति. इदानीं विन्यासः कथं भवति इति वदामि. तत्र कोशे भिन्नभिन्नशब्दानाम् अर्थाः दत्ताः. प्रत्येकस्य अर्थस्य अत्र सञ्चिकायां पङ्क्तित्रयं भवति, पङ्क्तित्रयम् एवम्, अस्य अस्य अर्थस्य पङ्क्तित्रयम्, अस्य अर्थस्य पङ्क्तित्रयम्, अस्य अर्थस्य पङ्क्तित्रयम् इति. जनः यः कोऽपि इच्छति अस्य किं प्रयोजनम् इति चेत्, प्रथमपङ्क्तौ अर्थशब्दाः न शिरःशब्दाः किम् अन्विष्यति, अन्वेष्यशब्दाः यत्किञ्चित् अन्विष्यति तद् अस्यां पङ्क्तौ भवति. इदानीं वैष्णवकोशं यथा मया दर्शितं, नाथमुनिः, नाथमुनिः रघुनाथमुनिः इति द्वयमपि अन्विष्यति चेदपि एषः अर्थः दर्शनीयः. तद् पश्यतु, एतद् मम सङ्गणके एवं डबल् क्लिक् करोमि चेत् एवम् आगच्छति, यामुनपितामहः दिव्यप्रबन्धप्रचारकः इति. एवमेव नाथमुनि इत्यन्विष्यामि चेदपि तदेव दर्शयति.